हनुमान जी के इस श्लोक महामंत्र को सुनते ही आपका शत्रु सीधा नरक लोक चला जाएगा, क्योंकि ऐसे शत्रुओं को स्वर्ग में जगह नहीं मिलती है भक्तों। जिसका विचार गंदगी से भरा हो, जो किसी असहाय, निर्धन और लाचार व्यक्ति पर अत्याचार करता हो, उसे स्वर्ग क्या नरक में भी जगह मिलना मुश्किल होता है भक्तों। आज आप जिस श्लोक महामंत्र उच्चारण को श्रवण करने वाले हैं, वो हनुमान जी का बहुत ही प्रभावशाली श्लोक है भक्तों, क्योंकि ये श्लोक हनुमान जी के उन 12 नाम से बनी हुई है, जिसका 108 बार उच्चारण को श्रवण करने पर हनुमान जी मनोवांक्षित फल प्रदान करते हैं भक्तों। ऐसा माना जाता है कि इसका पाठ का जाप करने से शनि की 7.5 ढैया और शत्रु बाधा से अतिशीघ्र मुक्ति मिलती है भक्तों। इसके प्रभाव से आपका शत्रु बहुत जल्द अपने गुनाहों का फल भुगतने लगेगा। हनुमान जी के इस श्लोक मंत्र का सबसे ज्यादा प्रभाव नरक चतुर्दशी, हनुमान जयंती, शनिवार और मंगलवार के दिन जाप करने, पाठ करने या श्रवण करने पर होता है। नरक चतुर्दशी दिवाली से एक दिन पहले छोटी दिवाली के दिन मनाई जाती है। धार्मिक मान्यताओं के अनुसार इस दिन यमराज की पूजा करने का विधान है। यमराज को काल भी कहा जाता है, क्योंकि इन्हें मृत्यु का देवता कहा जाता है। इस दिन यमराज की पूजा करने से अकाल मृत्यु नहीं आती है और यमराज पूजा से प्रसन्न होने पर लंबी आयु का वरदान देते हैं। अगर इस दिन कोई भक्त यमराज के साथ हनुमान जी की पूजा करते हैं तो उन्हें लंबी आयु का वरदान तो मिलेगा ही मिलेगा, साथ ही साथ हनुमान जी उनके सभी शत्रुओं को नाश करते हुए सभी मनोकामनाओं को पूर्ण करेंगे। धार्मिक कथाओं के अनुसार ऐसा कहा जाता है कि जो व्यक्ति हनुमान जी की पूजा करते हैं, उन्हें काल यानी यमराज भी कुछ नहीं बिगाड़ सकते हैं। इस दिन हनुमान चालीसा भी पढ़कर आप हनुमान जी का आशीर्वाद प्राप्त कर सकते हैं, क्योंकि नरक चतुर्दशी के दिन हनुमान जी की भक्ति का विशेष महत्व है भक्तों। वैसे तो इस कलयुग में हनुमान जी सब दिन हमेशा अपने भक्तों के दुख को दूर करने के लिए तैयार रहते हैं। अगर आप हनुमान जी की विशेष कृपा प्राप्त करना चाहते हैं तो हनुमान जी के 12 नाम से बने इस स्तुति श्लोक महामंत्र उच्चारण को सच्ची श्रद्धा भाव से सुनते समय सभी शत्रुओं से मुक्ति और सभी मनोकामनाओं की पूर्ति करने की विनती हनुमान जी और प्रभु श्री राम जी से करते हुए श्लोक महामंत्र उच्चारण को पूरा 108 बार जरूर सुने। याद रहे भक्तों, साथ में प्रभु श्री राम का भी ध्यान जरूर करें, आशीर्वाद मिलना तय होगा भक्तों। हनुमानंजनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानंजनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानंजनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानंजनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानंजनासूनो वायुपुत्रो महाबलः राम
रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः राम
रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः
स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः
रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः
रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः
रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः
स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्ठः
रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादश
द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्ठः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः
रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत् हनुमानञ्जनाशूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि
कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखा पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः राम
कामेष्टः फल्गुंसखः पिङ्गाक्षोमितविक्रमः उदधीक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करें। प्रभु श्री राम और हनुमान जी आपके सभी कष्टों का निवारण अवश्य करेंगे। सियावर रामचंद्र की जय, पवन सुत हनुमान की जय, बगल में लखन लाल की जय। जय जय सीताराम, जय बालाजी महाराज, जय बागेश्वर धाम सरकार।